मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रे किं सूत्रं पाठनीयं? षष्ठोटि अभवत् खलु? इदानीं मोनुस्वारः मोनुस्वारः इति सूत्रं पाठनीयं भवतु। मोनुस्वारः मह इति षष्ठी, मह इति षष्ठी वर्तते। अत्र पदस्य इति अधिकारसूत्रं वर्तते। तथा च अत्र किं भवति, मह इति षष्ट्यन्तं पदस्य इत्यस्य विशेषणं वर्तते। अतः येन विधिस्तदन्तस्य इति परिभाषया तदन्तविधिरङ्गीक्रियते। तथा च मान्तस्य पदस्य इत्यर्थः। अनुस्वारः इति सूत्रे एव वर्तते। हलि सर्वेषाम् इति सूत्रेण हलि इत्यनुवर्तते। तथा च सूत्रार्थः एवं सम्पद्यते। मान्तस्य पदस्य अनुस्वारः स्यात् हलि इति। मान्तस्य पदस्य अनुस्वारः स्यात् हलि। अस्य उदाहरणं पश्यतु। हरिं वन्दे इत्यस्ति। हरिं वन्दे इति। हरिम् इत्यत्र मकारः वर्तते पदान्ते। पदस्य अर्थात् मान्तपदं वर्तते। मान्तपदस्य अनुस्वारः स्यात् हलि। हल् वर्णः परे वर्तते, वकारः। तथा च अत्र पदस्य स्थाने यदि भवति चेत् तर्हि सम्पूर्णं हरिम् इति पदं गत्वा तत्र अनुस्वारः स्यात्। अतः तत्र अन्यापि परिभाषा प्रवर्तते, अलोन्त्यस्य इति। अलोन्त्यस्य अर्थात् यत्र षष्ठीविभक्त्या निर्देशः क्रियते तत्र अन्त्यस्य अलः आदेशः। तथा च अत्र किं भवति, मकारस्यैव भवति, न तु सर्वस्य पदस्य। तथा च हरिम् इत्यत्र मकारस्य अनुस्वारः आगच्छति चेत् तदा हरिं वन्दे इति रूपं भवति। अत्र पदस्य इति किम् इति, अर्थात् मान्तस्य पदस्य इति कुतः उच्यते, कस्मात् कारणात्? मास्तु केवलं यस्य कस्यापि, पदस्य वा भवतु अपदस्य वा भवतु, यस्य कस्यापि मकारस्य हल्वर्णे परे अनुस्वारः भवति इति यदि वदामः तर्हि किं स्यात्, गम्यते इत्यत्र समस्या भवति। गम्यते, गमु इति धातुः, गम्यते इति कर्मणि लट्लकारि प्रयोगः। तत्र गम्यते इत्यत्र गम् यते इत्यत्र तावत् ते प्रत्ययः अग्रे वर्तते, न पदान्तः। गमु इति यद्वर्तते धातुः, यः धातुः सः न पदान्तः वर्तते। तथा च तत्रापि किं स्यात्, गमु इत्यत्रापि यदि पदस्य इति न वदामः तर्हि अपदस्यापि गमु इति धातोः धात्ववयवस्य मकारस्यापि अनुस्वारः स्यात्, परन्तु तत्र अस्माकं न इष्टः। अतः पदस्य इत्युक्तं। परन्तु अत्र मान्तस्य पदस्य इत्युक्तत्वात् अत्र गम्यते इत्यत्र मान्तपदं नास्ति, मान्तः वर्तते इति कृत्वा तत्र इदं सूत्रं न प्रवर्तते। तथा च गम्यते इत्येव तिष्ठति। अतः पदस्य इति आवश्यकम् इति इत्यभिप्रायः। एवम् अनन्तरं वदामि। अनन्तरं तावत् एवं भवति, पश्यतु। हरे कृष्ण। ಹರಿ ಕೃಷ್ಣ. ಯಾರೋ ಬೇರೆಯವರಿಗೆ ಹೋಗಿದೆ. ಸಾರಿ, ರಾಂಗ್ ನಂಬರ್ ಆಗಿ ಬಂತು. ಸಾರಿ. तत्र पदस्य इत्युक्तत्वात् गम्यते इत्यत्र न भवति इत्यभिप्रायः। एवमेव अनन्तरं सूत्रं विद्यते, नश्चापदान्तस्य झलि इति। नश्चापदान्तस्य झलि, नस्य मस्य च अपदान्तस्य झलि अनुस्वारः इति सूत्रार्थः।
अत्र नश्चापदान्तस्य जलि इति सूत्रे तावत् एवं कृतं वर्तते, चकारः वर्तते नश्चापदान्तस्य जलि नः च इति। च इति इत्यस्मात् मस्य इत्यपि अत्र अनुवर्तनं क्रियते, अनुकर्षणं क्रियते मस्य इति। तथा च नः इति षष्ठी, मः इत्यपि षष्ठी। तथा च नस्य मस्य च अपदान्तस्य, पूर्वं तावत् पदान्तस्य इत्युक्तम्, इदानीम् अपदान्तस्य झलि अनुस्वारः, झल् वर्णे परे अनुस्वारः भवति इति। पश्यतु, इदानीं तत्र यशान् इति तालव्यनकारः वर्तते, यशान् सि इति। यशान् सि इत्यवस्थायाम्, अर्थात् यशस् शब्दस्य प्रथमा बहुवचनं रूपं यशः यशसि यशांसि इति। तत्र यशान् सि इत्यवस्थायां तत्र नस्य नकारः, तालव्यनकारः वर्तते। तादृशनकारस्य सि इत्यत्र सकारः झल् वर्णः वर्तते। झल् वर्णस्य परे सत्वात् इदानीं किं भवति, तत्र अनुस्वारः भवति, तदा यशांसि इति रूपं भवति, यशांसि इति। एवमेव आक्रम्स्यते इति। आक्रम्स्यते इत्यत्र क्रमुपादविक्षेपे इति धातुः, तत्र लृट्लकारे, भविष्यति लृट्लकारे प्रथमपुरुष एकवचने इदं रूपं भवति। आक्रमुष्यते इत्यस्ति, आक्रमुष्यते इति। आक्रमुष्यते इत्यवस्थायाम् आक्रमु इत्यत्र अपदान्तस्य मस्य इत्युक्तत्वात् अपदान्तभूतमकारः वर्तते, अतः तस्य अनुस्वारे कृते किं भवति, आक्रम्स्यते इति रूपं भवति। अत्र झलि किम् इति पृच्छति। झलि किम्, यदि झल् वर्णे परे इति न वदामः तर्हि किं स्यात् इति चेत्, यदि झल् वर्णे परे इति न वदामः तर्हि किं नम्यते मन्यते इत्यत्रापि नम्यते नम्यते इत्यस्ति। नम्यते इत्यत्रापि नमुयते इत्यस्ति। नमुयते इत्यवस्थायां यते इत्यत्र यकारः हल् वर्णः वर्तते इति कृत्वा तत्रापि स्यात् मकारस्य अपदान्तः मकारः वर्तते, तत्रापि अनुस्वारः स्यात्, परन्तु तत्र न इष्टः। अत एव पश्यतु, पूर्वं तावत् पदस्य इति किम् इत्यत्र गम्यते इति उदाहरणं दत्तं, बहु जागरूकतया उदाहरणं दास्यं तत्र। कुतः इत्युक्ते झल् वर्णे परे तावत् तत्रापि अनुस्वारः भवत्येव, परन्तु यत्र हल् वर्णः अर्थात् झल् भिन्नवर्णः भवति चेत् तत्र न भवति इत्यभिप्रायः अनुस्वारः। एवं मन्यते इत्यपि उदाहरणं भवति। मन्यते इत्यत्र मन्यते इति तावत् नकारस्य नान्तस्य उदाहरणम्, अपदान्तभूतस्य नान्तस्य उदाहरणं भवति। एवं मकारान्तस्य अपदान्तस्य मकारस्य उदाहरणं भवति नम्यते इति। उभयत्रापि न भवति इत्यभिप्रायः झलि इत्युक्तत्वात्। यदि झलि इति न वदामः तत्रापि स्यात्, अनिष्टं सञ्जायेत। एवम् अनन्तरं सूत्रं वर्तते अनुस्वारस्य ययि परसवर्णः इति। अनुस्वारस्य ययि परसवर्णः त्रिपदात्मकं सूत्रं वर्तते। तत्र पश्यतु, ययि इति सप्तमी श्रूयते। ययि इति सप्तम्याः श्रवणात् कः अर्थः ज्ञायते, ययि वर्णे परे इति अर्थः ज्ञायते। अनुस्वारस्य इति षष्ठी श्रवणात् अनुस्वारस्य स्थाने इति षष्ठीस्थाने योग इति ज्ञायते। किं भवति, कः भवति इत्युक्ते परसवर्णः इति सूत्रे एव उक्तवन्तः। तथा च अत्र अनुवृत्तेः अपि आवश्यकता नास्ति। यस्य कस्यापि सूत्रस्य पदस्य वा अनुवृत्तिः अत्र नास्ति। तथा च सूत्रेणैव अर्थः स्पष्टीभविष्यति इति कृत्वा तत्र किं स्पष्टीभूतः वर्तते इति कृत्वा स्पष्टम् इत्येव लिखति तत्र भवान् भट्टोजि महोदयः।
अनुस्वारस्य ययि परसवर्णः इति तत्र उदाहरणं पश्यतु अनुस्वारस्य ययि पर अंकितः इत्यस्ति अंकितः इति अंकितः इत्यत्र यद्यपि सर्वत्रापि अम् इति तत्र अनुस्वार एव वर्तते मोनुस्वारः इति सूत्रेण वा भवतु अन्यत् सूत्रेण वा भवतु तत्र अनुस्वारः वर्तते यदा अनुस्वारः वर्तते तदा किं भवति परसवर्णः भवति अनुस्वारस्य ययि परसवर्णः इति परसवर्णः इत्युक्ते अंकितः इत्यत्र कितः इति कवर्गः वर्तते तत्सवर्णः कः भवति इत्युक्ते कवर्गः परनिमित्तः अत्र ककारः तत्सवर्णः नाम कवर्गः भवति सः अनुस्वारस्य भवन् नासिकस्थानसाम्यात् ङकार एव भवति इत्यभिप्रायः तथा च किं भवति अंकितः इति रूपं सिद्ध्यति एवमेव अंचितः इत्यत्रापि अंचितः इत्यत्रापि किं भवति तत्र अन् च इति स्थिते अन् च इति अं च इति भवति तत्र अं च इत्यवस्थायां अंचु तत्र किं भवति अम् इत्यत्र विद्यमान अनुस्वारस्य परसवर्णः नाम पर अर्थात् तत्र परनिमित्तः अत्र भवति चकारः तत्सवर्णः चवर्गः भवति चेत् तत्र अनुस्वारस्य स्थाने भवन् नासिकस्थानसाम्यात् ञकारः भवति तथा च अंचितः इति भवति एवमेव कुम्ठितः इत्यत्र शान्तः इत्यत्र गुम्पितः इत्यत्र सर्वत्रापि एवमेव द्रष्टव्यम् परन्तु अत्र कुर्वन्ति इत्यस्ति कुर्वन्ति इत्यत्र णत्वं स्यात् इति कुतः इत्युक्ते कुर्वन्ति इत्यस्ति कुर्वन् इत्यत्र नकारः वर्तते नकारः यदा वर्तते तदा किं भवति इत्युक्ते अग्रे शब्दप्रकरणे किञ्चित् सूत्रम् आयाति रसाभ्यां नोणः समानपदे इति सूत्रम् आयाति अट्कुप्वाङ्गं व्यवायेपि रसाभ्यां नोणः समानपदे इति तत्र नकारस्य णत्वं वक्ति तस्य सूत्रार्थः कः इति तत्रैव पश्यामः इदानीं नस्य णः स्यात् इति नकारस्य णत्वं भवति इति उक्तवान् नकारस्य णत्वम् अर्थात् रसाभ्यां नोणः समानपदे इति सूत्रेण णत्वस्य प्राप्तिः वर्तते यदा णत्वस्य प्राप्तिः वर्तते तस्मिन्नेव काले अत्र अनेन अर्थात् अनुस्वारस्य ययि परसवर्णः नश्चापदान्तस्य झलि इति सूत्रेण नश्चापदान्तस्य झलि इति सूत्रेण तावत् तत्र अनुस्वारस्यापि प्रसक्तिः वर्तते नश्चापदान्तस्य इति सूत्रेण तथा च कः सूत्रः भवति अत्र इति चेत् परविप्रतिषेधे परं कार्यम् इत्यस्ति नियमः अत्र परकार्यं नाम किं भवति रसाभ्यां नोणः समानपदे इत्येव भवति परन्तु रसाभ्यां नोणः समानपदे इति सूत्रं त्रिपाद्यां वर्तते एवं नश्चापदान्तस्य झलि इति सूत्रमपि त्रिपाद्यामेव विद्यते अर्थात् अत्र प्रथमं सूत्रं भवति नश्चापदान्तस्य झलि अनन्तरं कतिपयसूत्राणि अनन्तरं सूत्रं भवति रसाभ्यां नोणः समानपदे इति तथा च पूर्वं प्रति परं शास्त्रम् असिद्धम् इत्यप्यस्ति त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं तथा च अनेन सूत्रेण णत्वे कृते अपि नश्चापदान्तस्य झलि इति सूत्रं शास्त्रदृष्ट्या अर्थात् सूत्रदृष्ट्या तत्र किं वर्तते णत्वम् आयाति वा तत्र णत्वं नास्ति अपि तु नकारः एव वर्तते इति कृत्वा नश्चापदान्तस्य झलि इति सूत्रेण किं भवति अनुस्वारः एव भवति तथा च तदा यदा अनुस्वारः भवति अनुस्वारे कृते सति अनन्तरं किं भवति अनुस्वारस्य ययि परसवर्णः इति
परसवर्णः भवति। परसवर्णः इत्युक्ते पुनः नकारः एव भवति। तथा च कुर्वन् इत्यत्र अनुस्वारस्य नकारः यदा भवति तदा कुर्वन्ति इति रूपं भवति। भोः इदानीं भवतु न त्वं यदा अनुस्वारस्य ययि परसवर्णः इति परसवर्णः कृतः अनन्तरं परसवर्णानन्तरं तत्र नत्वस्य प्राप्तिः भवति खलु इति चेत् भोः तदापि नत्वं न प्राप्नोति। कुतः इत्युक्ते पश्यतु, तत्र अनुस्वारस्य ययि परसवर्णः इति सूत्रेण यः अनुस्वारस्य परसवर्णः कृतः वर्तते सः परसवर्णः आगतः इति, अर्थात् नकारः आगतः इति इदं सूत्रं न जानाति। अर्थात् रसाभ्यां नोणः समानपदे इति सूत्रं न जानाति। कुतः इदं सूत्रं कुत्र वर्तते इत्युक्ते त्रिपाद्यामेव विद्यते। तथा च त्रिपाद्यामपि कुत्र विद्यते इत्युक्ते त्रिपाद्यां रसाभ्यां नोणः समानपदे इति अनन्तरं कतिपयसूत्राणि अनन्तरं विद्यते अनुस्वारस्य परसवर्णः इति। तथा च पूर्वं प्रति परं शास्त्रम् असिद्धम् इत्युक्तत्वात् पूर्वसूत्रस्य रसाभ्याम् इति सूत्रस्य परशास्त्रम् इत्युक्ते अनुस्वारस्य यः परसवर्णः इति सूत्रेण यः परसवर्णः आगतः तत् शास्त्रम् असिद्धं भवति। अर्थात् तत्र नकारः वर्तते इत्येव न ज्ञायते अनेन सूत्रेण। अर्थात् शास्त्रदृष्ट्या तत्र नकारः अस्ति इति न जानाति इदं सूत्रम्, अतः नत्वं न भवति। तदेव तत्र लिखति। पश्यतु भट्टोजिमहोदयः, कुर्वन्ति इत्यत्र नत्वे प्राप्ते तस्य असिद्धत्वात् अनुस्वारे प्रथमतः किं कर्तव्यं? कुर्वन्ति इत्यत्र नत्वस्य प्रसक्तिः वर्तते, एवं नश्चापदान्तस्य झलि इत्यनेन अनुस्वारस्यापि प्रसक्तिः वर्तते। कः आगच्छति इत्युक्ते पूर्वसूत्रत्वात् अनेन सूत्रेण अनुस्वारः एव भवति इत्यभिप्रायः। तथा तत्र वक्ति कुर्वन्ति इत्यत्र नत्वे प्राप्ते तस्य असिद्धत्वात् अनुस्वारे कृते। अनन्तरं अनुस्वारस्य परसवर्ण इति परसवर्णे च कृते तस्य असिद्धत्वात् पुनः नत्वं न भवति। कुर्वन्ति इति परसवर्णानन्तरं नत्वं स्यात् इत्युक्ते तदापि नत्वं न भवति इत्यभिप्रायः। एवम् अनन्तरं सूत्रं वर्तते वा पदान्तस्य इति। वा पदान्तस्य अनुस्वारस्य ययि परे परसवर्णः वा स्यात् इति। अत्र पदान्तस्य इति अनुवृत्तं वर्तते। पदान्तस्य इति अनुस्वारस्य ययि परसवर्णः इति सम्पूर्णं सूत्रम् अनुवर्तते। तथा च इदानीं किं भवति? पदान्तस्य अनुस्वारस्य ययि परे परसवर्णः वा स्यात्। पूर्वम् अनुस्वारस्य ययि परसवर्णः इति परसवर्णः उक्तवन्तः, परन्तु पदान्तः यदि पदान्तः भवति चेत् अनुस्वारः तदा परसवर्णः विकल्पेन आगच्छति इत्यभिप्रायः। तथा च इदानीं तत्र त्वं करोषि इत्यस्ति। त्वं करोषि इति त्वं करोषि इत्यवस्थायां किं भवति? मोनुस्वारः इति सूत्रेण अनुस्वारः भवति। अनुस्वारे कृते अनन्तरं किं भवति? अनेन सूत्रेण, अर्थात् अनुस्वारस्य ययि परसवर्ण इति नित्यतया प्राप्तस्य विकल्पः क्रियते। इदं सूत्रं नित्यतया प्राप्तं वर्तते परसवर्णः। तत्र प्राप्तस्य परसवर्णस्य नित्यतया प्राप्तस्य विकल्पः अनेन सूत्रेण, अर्थात् पदान्तस्य अनुस्वारस्य ययि परे परसवर्णः वा इति उक्तत्वात् विकल्पेन भवति। तथा च तत्र विकल्पेन परसवर्णः नाम इत्र कः भवति? पूर्वनिमित्तम् अत्र अर्थात् परसवर्णः इत्युक्तत्वात् तत्र परनिमित्तम् अत्र किं वर्तते? करोषि इत्यत्र ककारः। तत्सवर्णः वर्णः नाम कवर्गः सम्पूर्णः। कवर्गः अपि कः भवति इत्युक्ते अनुस्वारस्य स्थाने भवन् नासिकास्थानसाम्यात् ङकारः एव भवति। तथा च त्वं करोषि इति रूपं भवति। विकल्प इत्युक्तत्वात् मोनुस्वारः इति अनुस्वारः एव तिष्ठति। त्वं करोषि इति रूपम्।
एवमेव संयन्त संयन्त इति रूपं यतः तत्र संयन्त इत्यस्ति संयन्त इत्यवस्थायां पदान्तः वर्तते सम् इत्यत्र मकारः यन्त इत्यत्र तावत् तत्र यैवर्णः परे वर्तते यैवर्णस्य परे विद्यमानत्वात् तत्रापि किं भवति यकार अर्थात् अनुस्वारः अर्थात् परसवर्णः भवति इत्युक्ते तत्र पूर्वमेव उक्तम् इति मन्ये यवलपरे यवलावा इति अनुनासिक अननुनासिकभेदेन यवला द्विधा इत्युक्तत्वात् तत्र अनुनासिकस्य स्थाने यः यकारः भवति सः अनुनासिकः एव भवति इति कृत्वा संयन्त इति रूपं यदा विकल्पः इत्युक्तत्वात् नो भवति चेत् तत्र मोनुस्वारः इति तत्र अनुस्वारः एव तिष्ठति एवं संवत्सरः एवमेव संवत्सरः यल्लोकं यम्लोकम् इति अत्र अनुस्वारस्य पक्षे अनुनासिकाः यवलाः अर्थात् यवलपरे यवलाव इत्युक्तत्वात् अर्थात् अनुनासिक अनुनासिकभेदेन यवला द्विधा इत्युक्तत्वात् अनुनासिकपक्षे तावत् तत्र किं भवन्ति यवला अपि अनुनासिकाः वर्णाः एव आदेशत्वेन आगच्छन्ति इत्यभिप्रायः। अनन्तरं मो राजि समक्वौ इति मो राजि समः क्वौ इति चतुष्पदात्मकं सूत्रं वर्तते चतुष्पदात्मकं सूत्रम् अत्र सूत्रस्य अयम् अभिप्रायः अत्र मोराजि समक्वौ इत्यत्र मह इत्यस्ति मह इति प्रथमान्तं पदम् अत्र मोनुस्वारः इत्यनेन सूत्रेण मह इति अनुवर्तते मह इति तावत् षष्ठी अर्थात् षष्ठी तावत् तत्र षष्ठीस्थाने योग इत्यनेन स्थाने इत्यपि भवति तथा च किं भवति इदानीं राजि इत्यस्ति राजि इति तु राजृदीप्तौ इति धातुः इकानिर्देशः कृतः वर्तते अहं पूर्वमेव एत्येदत्यूट्सु इत्यत्र व्याख्याने उक्तवान् इक्ष्टिपौ धातुनिर्देशे इति तथा च तत्र यथा तिपा वा अथवा इग्वर्णेन वा निर्देशः भवति अत्र इग्वर्णेन अर्थात् इकानिर्देशः वर्तते राजि इति सप्तम्यन्ततया वर्तते क्वौ इति वर्तते क्वौ इत्युक्ते राजि इत्यस्य विशेषणं वर्तते तथा च विशेषणं तदन्तस्य संज्ञा राजि इति सप्तम्यन्तं वर्तते इति कृत्वा क्विबन्ते राजतौ परे इति समः इति सूत्रे वर्तते समः इति अवयवषष्टि मस्य इति तावत् पूर्वसूत्रेण मोनुस्वारः इति सूत्रेण अनुवर्तनं कृतः तत्र मस्य मकार समः अवयवस्य मस्य स्थाने मह एव स्यात् मह विधीयते मकारः आगच्छति इति तथा च इदानीं सम्राट् इति उदाहरणं तस्य सम्राट् इत्यत्र सम् इति मकारः वर्तते राट् इत्यत्र तावत् राजृदीप्तौ धातुः क्विबन्तरूपं भवति तत् क्विबन्तरूपं तथा च क्विबन्त राजृधातुः परे वर्तते तत्र मकारस्य मकारः एव भवति कुतः इदं सूत्रम् उक्तम् इत्युक्ते पूर्वं तावत् मकारस्य स्थाने वापदान्तस्य इत्यादि सूत्रेण तावत् मोनुस्वारः इति सूत्रेण अनुस्वारः स्यात् अनुस्वारः परन्तु तेन सूत्रेण अनुस्वारः अपि न भवति अनन्तरं परसवर्णः अपि विकल्पेन न भवति किन्तु मकार एव भवति इति वक्तुम् इदं सूत्रम् आरब्धं तथा च तत्र सम्राट् इत्यत्र मकारः एव तिष्ठति अनुस्वारो वा अन्यद्वा किमपि न भवति इत्यभिप्रायः एवम् अवगतं वा अवगतं भो अवगतं वा हाँ यदि प्रश्नः वर्तते चेत् पृच्छतु एतावत् अद्य अलम् अग्रे किञ्चित् व्याख्यानं वर्तते तत्र यथासङ्ख्यमनुदेशः समानाम् इति सूत्रमायाति तत्र किञ्चित् व्याख्यानं वर्तते श्वः पश्यामः तत् सूत्रं भवतु वा भवतु
व्यासाय भवनाशाय शिष्याय गुणराशे हृदय शुद्धि विद्या मध्वाय च नमो नमः तपस्वाध्याय शुश्रूषा कृष्ण पूजय प्रथम मुनि विश्वेश मिशन वंदे परिव्राट चक्रवर्ती नमः